कस्यापि ताडनं नैव कस्यापि ताडनं नैव कस्यापि ताडनं नैव करणीयं कदाचन करणीयं कदाचन करणीयं कदाचन अपशब्दापमानादिस् अपशब्दापमानादिस् अपशब्दापमानादिसूक्ष्महिंसापि नैव च सूक्ष्महिंसापि नैव च सूक्ष्महिंसापि नैव च कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च कस्यापि ताडनं नैव करणीयं कदाचन अपशब्दापमानादिसूक्ष्महिंसापि नैव च